CIET NCERT द्वारा प्रस्तुतमस्ति सप्तम कक्षायाः संस्कृतध्वनि पाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 45-शतम्। परिशिष्टं 2। अत्र पृष्ठे दक्षिणभागे एकं QR कोड् अस्ति। QR कोड् मध्ये वयं पाठसम्बद्धाम् अन्यां सामग्रीमपि प्राप्नुमः। धातुरूपाणि। लकाराः क्रियापदानां रूपाणि। सामान्यतः संस्कृतभाषायां 200 धातवः सन्ति। तेभ्यः तिङ् प्रत्ययान् योजयामः चेत् ते एव तिङन्ताः भवन्ति। तिङ् प्रत्ययाः येषाम् अन्ते सन्ति ते तिङन्ताः अथवा लकाराः इति वक्तुं शक्नुमः। धातवः त्रिप्रकारकाः भवन्ति। 1 परस्मैपदिधातवः, 2 आत्मनेपदिधातवः, 3 उभयपदिधातवः। परस्मैपदिधातूनां लट्लकारस्य रूपाणि। वर्तमानकालः लट्लकारः वर्तमानकालः। पठधातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः पठति पठतः पठन्ति। मध्यम पुरुषः पठसि पठतः पठत। उत्तम पुरुषः पठामि पठावः पठामः। वाक्यप्रयोगश्च पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः बालः पठति बालौ पठतः बालाः पठन्ति। मध्यम पुरुषः त्वं पठसि युवां पठतः यूयं पठत। उत्तम पुरुषः अहं पठामि आवां पठावः वयं पठामः। एवं लिख खाद वद मिल हस चल त्यज स्मृ अथवा स्मर पा अथवा पिब क्रीड नी नय पृच्छ अथवा पृच्छ भू भव दृश अथवा पश्य गम अथवा गच्छ इत्यादयः। विशेषधातवः। अस् धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः अस्ति स्तः सन्ति। मध्यम पुरुषः असि स्थः स्थ। उत्तम पुरुषः अस्मि स्वः स्मः। पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः करोति कुरुतः कुर्वन्ति। मध्यम पुरुषः करोषि कुरुथः कुरुथ। उत्तम पुरुषः करोमि कुर्वः कुर्मः। श्रु धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः शृणोति शृणुतः शृण्वन्ति। मध्यम पुरुषः शृणोषि शृणुथः शृणुथ। उत्तम पुरुषः शृणोमि शृण्वः अथवा शृणुवः शृणुमः अथवा शृणुमः। दा धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः ददाति दत्तः ददति। मध्यम पुरुषः ददासि दत्थः दत्थ। उत्तम पुरुषः ददामि दद्वः दद्मः। ज्ञा धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः जानाति जानीतः जानन्ति। मध्यम पुरुषः जानासि जानीथः जानीथ। उत्तम पुरुषः जानामि जानीवः जानीमः। क्री धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः क्रीणाति क्रीणीतः क्रीणन्ति। मध्यम पुरुषः क्रीणासि क्रीणीथः क्रीणीथ। उत्तम पुरुषः क्रीणामि क्रीणीवः क्रीणीमः। आत्मनेपदिधातूनां लट्लकारस्य रूपाणि। वर्तमानकालः लट्लकारः वर्तमानकालः। भाष धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः भाषते भाषेते भाषन्ते। मध्यम पुरुषः भाषसे भाषेथे भाषध्वे। उत्तम पुरुषः भाषे भाषावहे भाषामहे। वाक्यप्रयोगश्च पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः सः भाषते तौ भाषेते ते भाषन्ते।
मध्यम पुरुषः त्वं भाषसे युवां भाषेथे यूयं भाषध्वे। उत्तम पुरुषः अहं भाषे आवां भाषावहे वयं भाषामहे। एवं स्पर्ध यत् वृद्ध वर्ध कूर्द कंप राज इत्यादयः। परस्मैपदी धातूनां लिट् लकारस्य रूपाणि। भविष्यत्कालः लिट् लकारः अर्थात् भविष्यत्कालः। पठ धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः पठिष्यति पठिष्यतः पठिष्यन्ति। मध्यम पुरुषः पठिष्यसि पठिष्यथः पठिष्यत्। उत्तम पुरुषः पठिष्यामि पठिष्यावः पठिष्यामः। लिख धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः लेखिष्यति लेखिष्यतः लेखिष्यन्ति। मध्यम पुरुषः लेखिष्यसि लेखिष्यथः लेखिष्यथ। उत्तम पुरुषः लेखिष्यामि लेखिष्यावः लेखिष्यामः। एवं खाद वद मिल हस चल त्यज स्मृ अथवा स्मर पा अथवा पिब क्रीड नी नय पृच्छ अथवा पृच्छ भू अथवा भव दृश अथवा पश्य गम अथवा गच्छ इत्यादयः। विशेष धातवः। अस् धातुः भू इति आदेशः भवति। पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः भविष्यति भविष्यतः भविष्यन्ति। मध्यम पुरुषः भविष्यसि भविष्यथः भविष्यत्। उत्तम पुरुषः भविष्यामि भविष्यावः भविष्यामः। क्रि धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः करिष्यति करिष्यतः करिष्यन्ति। मध्यम पुरुषः करिष्यसि करिष्यथः करिष्यत्। उत्तम पुरुषः करिष्यामि करिष्यावः करिष्यामः। एवं अन्यानि अपि श्रु श्रोष्यति दा दास्यति ज्ञा ज्ञास्यति क्रीय क्रेष्यति इत्यादयः। पृष्ठ संख्या 850। आत्मनेपदी धातूनां लिट् लकारस्य रूपाणि। भविष्यत्कालः लट् लकारः वर्तमानकालः। भाष धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः भाषिष्यते भाषिष्येते भाषिष्यन्ते। मध्यम पुरुषः भाषिष्यसे भाषिष्येथे भाषिष्यद्वे। उत्तम पुरुषः भाषिष्ये भाषिष्यावहे भाषिष्यामहे। यत् धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः यतिष्यते यतिष्येते यतिष्यन्ते। मध्यम पुरुषः यतिष्यसे यतिष्येथे यतिष्यद्वे। उत्तम पुरुषः यतिष्ये यतिष्यावहे यतिष्यामहे। एवं स्पर्ध वृद्ध अर्थात वर्ध कूर्द कंप राज इत्यादयः। लङ् लकारः भूतकालः। पठ धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः अपठत् अपठताम् अपठन्। मध्यम पुरुषः अपठः अपठतम् अपठत्। उत्तम पुरुषः अपठम् अपठाव अपठाम। लिख धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः अलिखत् अलिखताम् अलिखन्। मध्यम पुरुषः अलिखः अलिखतम् अलिखत्। उत्तम पुरुषः अलिखम् अलिखाव अलिखाम। एवं लिख खाद वद पृच्छ पृच्छ मिल क्रीड हस चल त्यज स्मृ अथवा स्मर पा अथवा पिब नी अथवा नय भू अथवा भव दृश अथवा पश्य गम अथवा गच्छ इत्यादयः। विशेष धातवः। अस् धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः आसीत् आस्ताम् आसन्। मध्यम पुरुषः आसीः आस्तम् आस्त। उत्तम पुरुषः आसम् आस्व आस्म। क्रि धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः अकरोत् अकुरुताम् अकुर्वन्। मध्यम पुरुषः अकरोः अकुरुतम् अकुरुत।
उत्तमपुरुषः अकर्वम् अकुर्व अकुर्म। शु धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः अशृणोत् अशृणुताम् अशृण्वन्। मध्यमपुरुषः अशृणोः अशृणुतम् अशृणुत। उत्तमपुरुषः अशृणुवम् अशृणुव अशृणुम। दा धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः अददात् अदत्ताम् अददुः। मध्यमपुरुषः अददाः अदत्तम् अदत्त। उत्तमपुरुषः अददाम् अदद्व अदद्म। पृष्ठसङ्ख्या 49 ज्ञा धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः अजनात् अजानीताम् अजानन्। मध्यमपुरुषः अजानाः अजानीतम् अजानीत। उत्तमपुरुषः अजानाम् अजानीव अजानीम। क्री धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः अक्रीणात् अक्रीणीताम् अक्रीणन्। मध्यमपुरुषः अक्रीणाः अक्रीणीतम् अक्रीणीत। उत्तमपुरुषः अक्रीणाम् अक्रीणीव अक्रीणीम। परस्मैपदिधातूनां लोट्लकारस्य रूपाणि आज्ञार्थे प्रार्थनार्थे विद्यर्थे निमन्त्रणार्थे आमन्त्रणार्थे। पठधातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः पठतु पठतां पठन्तु। मध्यमपुरुषः पठ पठतं पठत। उत्तमपुरुषः पठानि पठाव पठाम। लिख धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः लिखतु लिखतां लिखन्तु। मध्यमपुरुषः लिख लिखतं लिखत। उत्तमपुरुषः लिखानि लिखाव लिखाम। एवं लिख खाद वद पृछ अथवा पृच्छ मिल क्रीड हस चल त्यज स्मृ अथवा स्मर पा अथवा पिब नी नय भू अथवा भव दृश पश्य गम अथवा गच्छ इत्यादयः। विशेष धातवः अस् धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः अस्तु स्तां सन्तु। मध्यमपुरुषः एदि स्तं स्त। उत्तमपुरुषः असानि असाव असाम। पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः करोतु कुरुतां कुर्वन्तु। मध्यमपुरुषः कुरु कुरुतं कुरुत्। उत्तमपुरुषः कर्वाणि कर्वाव कर्वाम। शु धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः शृणोतु शृणुतां शृण्वन्तु। मध्यमपुरुषः शृणु शृणुतं शृणुत। उत्तमपुरुषः शृण्वानि शृण्वाव शृण्वाम। दा धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः ददातु दत्तां ददतु। मध्यमपुरुषः देहि दत्तं दत्त। उत्तमपुरुषः ददानि ददाव ददाम। पृष्ठसङ्ख्या 60 ज्ञा धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः जानातु जानीतां जानन्तु। मध्यमपुरुषः जानीहि जानीतं जानीत। उत्तमपुरुषः जानानि जानाव जानाम। क्री धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः क्रीणातु क्रीणीतां क्रीणन्तु। मध्यमपुरुषः क्रीणीहि क्रीणीतं क्रीणीत। उत्तमपुरुषः क्रीणानि क्रीणाव क्रीणाम। परस्मैपदिधातूनां विधिलिङ्गलकारस्य रूपाणि आज्ञार्थे प्रार्थनार्थे विद्यर्थे निमन्त्रणार्थे आमन्त्रणार्थे। पठधातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः पठेत् पठेतां पठेयुः। मध्यमपुरुषः पठेः पठेतं पठेत्। उत्तमपुरुषः पठेयं पठेव पठेम। लिख धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः
लिखेत लिखेताम लिखेयुः। मध्यम पुरुषः लिखेः लिखेतं लिखेत। उत्तम पुरुषः लिखेयं लिखेव लिखेम। एवं खाद वद पृच्छ अथवा पृच्छ, मिल क्रीड हस चल त्यज स्मृ अथवा स्मर, पा अथवा पिब, नी अथवा नय, भू अथवा भव, दृश्य अथवा पश्य, गम अथवा गच्छ इत्यादयः। विशेष धातवः। अस् धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः स्यात् स्यातां स्युः। मध्यम पुरुषः स्याः स्यातं स्यात्। उत्तम पुरुषः स्यां स्याव स्याम। क्री धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः कुर्यात् कुर्यातां कुर्युः। मध्यम पुरुषः कुर्याः कुर्यातं कुर्यात्। उत्तम पुरुषः कुर्यां कुर्याव कुर्याम्। शु धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः शृणुयात् शृणुयातां शृणुयुः। मध्यम पुरुषः शृणुयाः शृणुयातं शृणुयात्। उत्तम पुरुषः शृणुयां शृणुयाव शृणुयाम। दा धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः दद्यात् दद्यातां दद्युः। मध्यम पुरुषः दद्याः दद्यातं दद्यात्। उत्तम पुरुषः दद्यां दद्याव दद्याम्। पृष्ठ संख्या 1/60। ज्ञा धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः जानीयात् जानीतां जानीयुः। मध्यम पुरुषः जानीयाः जानीयातं जानीयात्। उत्तम पुरुषः जानीयां जानीयाव जानीयाम। क्री धातुः पुरुषः एकवचनं द्विवचनं बहुवचनं। प्रथम पुरुषः क्रीणीयात् क्रीणीयातां क्रीणीयुः। मध्यम पुरुषः क्रीणीयाः क्रीणीयातं क्रीणीयात्। उत्तम पुरुषः क्रीणीयां क्रीणीयाव क्रीणीयाम। अधिकं जानीमः। संधिनां सामान्यः परिचयः। संधयः उच्चारणसमये परस्परं वर्णानाम् अत्यन्तं सामीपं संहिता भवति। यदा संहिता भवति तदा वर्णेषु परिवर्तनं भवति। एवं प्रकारेण यत्र संहिता द्वारा वर्णानां परिवर्तनं भवति तस्यैव संधिः इति नाम। व्याकरणे प्रमुखतया 3 संधयः सन्ति। तेषां पुनः बहवः प्रभेदाः सन्ति, यथा संधि 1 स्वरसन्धिः, 2 व्यञ्जनसन्धिः अथवा हलसन्धिः, 3 विसर्गसन्धिः। स्वरसन्धयः अच्सन्धयः 7 प्रकाराः। 1 सवर्णदीर्घसन्धिः, 2 गुणसन्धिः, 3 वृद्धिसन्धिः, 4 यणसन्धिः, 5 अयादिसन्धिः, 6 पूर्वरूपसन्धिः, 7 प्रकृतिभावसन्धिः। एतेषु स्वरसन्धिषु केषाञ्चन सन्धीनां सामान्यः परिचयः अत्र प्रदत्तः वर्तते। 1 सवर्णदीर्घसन्धिः अ इ उ रि एतेषां वर्णानाम् अनन्तरं यदि समानवर्णः भवति तर्हि तयोः द्वयोः वर्णयोः स्थाने एकः दीर्घः आदेशः भवति। नियमः क अ धन अ बराबर आ, ख अ धन आ बराबर आ, ग आ धन अ बराबर आ, घ आ धन आ बराबर आ। दीर्घस्य आवर्णादेशस्य उदाहरणानि पठन्तु। तत्रापि तत्र धन अपि अधन अ बराबर आ, तथापि तथा धन अपि आ धन अ बराबर आ। दीर्घस्य ई वर्णादेशस्य उदाहरणानि पठन्तु। रवीन्द्र रवि धन इन्द्रः ई धन ई बराबर ई। गौरीति गौरी धन इति
ई धन ई बराबर ई। दीर्घस्य उ वर्णादेशस्य उदाहरणानि पठन्तु। गुरूपदेशः, गुरु धन उपदेशः, उ धन उ बराबर उ। वधूपचारः, वधु धन उपचारः, उ धन उ बराबर उ। दीर्घस्य रि वर्णादेशस्य उदाहरणानि पठन्तु। मातृणं, मातृ धन ऋणं, रि धन रि बराबर रि। भ्रातॄणं, भ्रातृ धन ऋणं, रि धन रि बराबर रि। पृष्ठ संख्या 62 द्वितीयं गुणसन्धिः। अ आवर्णयोः इ ई परे एकारः आदेशः भवति। अ आवर्णयोः उ ऊ परे ओकारः आदेशः भवति। तथैव अ आवर्णयोः रि री परे अर् आदेशः भवति। एते गुणाक्षराणि भवन्ति। नियमः: एकः, अ अथवा आ धन ई अथवा ई बराबर ए। द्वितीयम्, अ अथवा आ धन उ अथवा उ बराबर ओ। तृतीयम्, अ अथवा आ धन रि अथवा रि बराबर अर। अ आवर्णयोः इ ई परे एकारस्य आदेशः। यथा सुरेन्द्रः, सुर धन इन्द्रः, अ धन ई बराबर ए। कथेति, कथा धन इति, आ धन ई बराबर ए। अ आवर्णयोः उ ऊ परे ओकारस्य आदेशः। परोपकारः, पर धन उपकारः, अ धन उ बराबर ओ। महोत्सवः, महाधन उत्सवः, आ धन उ बराबर ओ। अ आवर्णयोः रि री परे अर आदेशः। सप्तर्षिः बराबर सप्त धन ऋषिः, अर्थात अ धन रि बराबर अर। महर्षिः बराबर महाधन ऋषिः, अर्थात आ धन रि बराबर अर। एवं प्रकारेण गुणसन्धेः अन्यानि उदाहरणानि भवितुम् अर्हन्ति। तृतीयं वृद्धिसन्धिः। अ आवर्णयोः ए ऐ परे ऐकारः आदेशः भवति। अ आवर्णयोः ओ औ परे औकारः आदेशः भवति। तथैव अ आवर्णयोः अर् आर् परे आर् आदेशः भवति। एषः एव वृद्धिः सन्धिः इति। ऐ औ आर् एते वृद्धि अक्षराणि भवन्ति। नियमः: अ अथवा आ धन ए अथवा ऐ बराबर ऐ। द्वौ, अ अथवा आ धन ओ अथवा औ बराबर औ। त्रयः, अ अथवा आ धन अर अथवा आर बराबर आर। अ आवर्णयोः ए ऐ परे ऐकारस्य आदेशः। एकैकं बराबर एक धन एकम, अर्थात अ धन ए बराबर ऐ। तथैव बराबर तथा धन एव, अर्थात आ धन ए बराबर ऐ। अ आवर्णयोः ओ औ परे औकारस्य आदेशः। परमौषधिः बराबर परम धन औषधिः, अर्थात अ धन ओ बराबर औ। मधुरौदनम, मधुर धन ओदनम, अर्थात अ धन ओ बराबर औ। चतुर्थम यण संधिः। इ अथवा ई, उ अथवा उ, रि अथवा री, लृ वर्णानाम् असवर्णस्वरे परे क्रमशः तयोः स्थानयोः क्रमशः य व र ल आदेशाः भवन्ति। ई वर्णयोः असवर्णस्वरे परे यकारः आदेशः भवति। उ वर्णयोः असवर्णस्वरे परे वकारः आदेशः भवति। रि री वर्णयोः असवर्णस्वरे परे रकारः आदेशः भवति। लृ वर्णात् असवर्णस्वरे परे लकारः आदेशः भवति। एषः एव यणसन्धिः इति।
य व र ल एते यणवर्णाः भवन्ति। नियमः एकम् अ अथवा आ धन ए अथवा ऐ बराबर ऐ। द्वितीयम् अ अथवा आ धन ओ अथवा औ बराबर औ। तृतीयम् अ अथवा आ धन अर अथवा आर बराबर आर। इ अथवा इ वर्णयोः असवर्णस्वरे परे यकारस्य आदेशः, यथा इत्यपि अर्थात इति धन अपि अर्थात इ धन अ बराबर य। तान्येव तानि धन एव अर्थात इ धन ए बराबर ये। उ अथवा उ वर्णयोः असवर्णस्वरे परे वकारस्य आदेशः, यथा मध्वरिः मधु धन अरिः अर्थात उ धन अ बराबर व। स्वागतम सु धन आगतम उ धन आ बराबर वा। इति परिशिष्टं द्वितीयं समाप्तम्। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं। ध्वन्याङ्कनं वीरेन्द्र रावत। वाचनस्वरः डॉक्टर चंचल झा। निर्माण सहयोगिनः कुसुमलता। निर्देशनं निर्माणं च विमलेश चौधरी। प्रस्तुतिः च CIET NCERT नवदेहली भारतम्। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं। ध्वन्याङ्कनं वीरेन्द्र रावत। वाचनस्वरः डॉक्टर चंचल झा। निर्माण सहयोगिनः कुसुमलता। निर्देशनं निर्माणं च विमलेश चौधरी। प्रस्तुतिः च CIET NCERT नवदेहली भारतम्।